जया शब्दानां शब्दस्तत्र पात्रासानवः बहवस्तदा पञ्चन्याजनध्वनिचक्रे हर्षास्तत्र स्वयं हरि गोकर्णं तु समालिङ्गायाङ्गरो स्वसदस्त्रिसं हरि स्वातृणज्ञानधनश्यामा पीतकोशे शवाससमा किरीटिना कुण्डलिनास्तरा चक्रे हरिचरात् तत्क्रमे मे स्थिता जीवा आश्वाचान्दाजला जातया विमानि स्थापितास्तेऽपि गोकर्णान्त्रपया तदा प्रेषिता हरिलोके ते यत्र गच्छन्ति योगिनः गोकर्णेन स गोपालो गोलोकं गोपवल्लभः कथाश्रवणान्तः प्रीतो निर्ययो भक्तवत्सला अयोध्यावासिना पूर्वं यथा रामेण सङ्गताः तथा कृष्णेन चिन्तेनीता गोलोकं योगिदुर्लभं यत्र दुर्यस्य सोमस्य सिद्धानं न गतिं कदाहं तं लोकं हि गतास्तेतु श्रीमद्भगवताश्रवणात् तं लोकमेकदास्तेतु श्रीमद्भगवताश्रवणात् मृगोत्रासे किं फलं वृन्दं मुञ्चाञ्जलं भक्ताः यज्ञेन कथाशूनं संकीर्तं करणेन गोकर्णकथाक्षार्वयैः पिताश्चाते गर्भगतान्न भूयावातं भूपरिणाञ्चने देहाशोषणैर्स्तम्भो विरुच्चैन चिरकाला सञ्चितैः यागे योगेश्च हसनयान्ति नातां गतिं वैः सप्ताह गाथाश्रवणेन यान्ति याम इतिहासामिमां पुण्यं साण्डल्योऽपि मुनीश्वराः पठेता चित्रकूटस्थो ब्रह्मनन्दापरिप्लुताः आख्यानमेतत्परमं पवित्रं श्रुतं सत्प्रदैविदमेवेदहेदघोषम श्रद्धे प्रयुक्तं पितृक्ताः मा वहे नियत्यां सोपाठान पुनरभवं च इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भगवत महात्म्ये गोकर्णो मोक्ष वर्णानां नाम पंचमो अध्याय। श्री नीता प्राणधन निताई गौड़ की जय। कुमारौचो अत्र ते सम्प्रवक्ष्यामि सप्ताह श्रवणो विधिम् सप्ताहैर्वसुमिच्छैव प्रायासाद्यो विधिस्मृता दैवज्ञं तुं समायुज्य मौर्यं मुहूर्तं पृच्छ्याय यत्नतः विवाहे यादृशं वित्तं तादृशं परिकल्पयेत् नभस्याश्विनोरजौ च मार्गशीर्षं शुचिर्नवा एते मासं कथाराम्भे श्रोत्रेणां मोक्षसूचिकाः मासानं विप्रवेहेयानि तानि त्याज्यानि सर्वथा देहे देशे तथा सेयं वर्ता प्रेष्या प्रयत्नताः भविष्यन्ति कथा चान्त्र आगन्तत्रं कुटुम्बिनिः दूरे हरिकथा केचिद्रूपेऽहं च अच्युतकीर्तनाः स्त्रिया शूद्रदयो ये च तेषां बोधो यतो भवेत् देशे देशे विरक्ता ये वैष्णवा कीर्तनोत्सुका तेष्वेव पत्रवेश्या च तलेखानामितीरितं सतां समाजतो भविताः सप्तरात्रं दुर्लभा अपूर्वकासरूपेण कथा चात्रा भविष्यति श्रीभागवतप्रीयूषपानाय रसलम्पटा भवन्ताश्च तथा शीघ्रम् आयाता प्रेम तत्परा नवनावकाशा कदाचिच्चेद्रिनमात्रं तथापि तु सर्वथा गमनं कार्यं क्षणोत्रैव सुदुर्लभा एवं कारणं तेषां कर्तव्यं विनयेन च आगन्तुकानां सर्वेषां वासस्थानानि कल्मयेत् तीर्थे वापि वने वापि गृहे वा श्रवणं तन्मतं विशालं वसुधा यत्र कर्तव्यं तत् कथास्तरं शोधनं मार्जनं भूमेर्लेपनं धातुमण्डनं ग्रहोपस्करामुद्धृत्याग्रहको कोणे निवेशयेत् आर्वाङ्क्यां पाञ्चातो यत्नदास्त्रिवाणीं प्रमेदयेत् कर्तव्यो मण्डपाप्रश्चैकदकदलीखण्डमण्डिता फलपुष्पादलैर्विश्वाग्नियुक्तानेन विराजिता चतुर्दिक्षोध्वजारोपो वसु सम्पदि विराजिता ऊर्ध्वं सप्तेह लोकाश्च कल्पनीया सविस्तरं
तेषु विप्रापरे विरक्ताश्च स्थापनीया प्रबोधीय च पूर्वं तेषाम् आसानानि कर्तव्यानि यथोत्तरं वक्तुमुच्चापि तथा दिव्यम् आसानं परिकल्पयेत् उदङ्गं मुखो भवेद्वक्ता श्रोतं वे प्रमुखांस्तदा प्रमुखं चेति च बध्ये दोक्ता श्रोतं तन्मुखस्तदा अथवा पूर्वदिग्गे आपूज्यपूजकदा कमध्यता श्रोतॄणाम् आगणे प्रोक्ता देशकालान् दीपो विदय वीरस्व वैष्णव विप्रो देशशास्त्रात् शुद्धिकरत दृष्टान्त कुल कुशलो वीरो वक्ता कार्योऽस्ति प्रियाम् अनेक धर्म विभ्रांता स्त्रीणाः पाखण्डवादिनः सुशास्त्रा कथोच्चारे याजस्ते यादि पंडिता भक्तं पाठ्य सहार्थमुञ्चास्ताप्यस्तादिता पंडिता संचेतानं लोकबोध्यान तत्परा भक्ता वक्त्रा चौरं प्रतर्कव्यां देशिनां दार्वाङ्गव्रताप्तये आनोदये सोऽहं निर्वर्ते शोचं निष्ज्ञानं समाचरे नित्यं पञ्चेतता कृतं सन्ध्यावं प्रयत्नतः कथा विघ्नविघाताय गणानाथा प्रपूजयेत् पितॄणां संस्कृतर्चां सुधायार्थं प्रयत्सितं समाचरेत मण्डलं च प्रसर्तव्यं तत्र स्थाप्य हरिस्तदा कृष्णमुद्दिश्य मात्रेण चयत् पूजाविधिं कर्मान् प्रदक्षिणानमस्कारं पूजान्ते स्तुतिमाचरेत संसारं सागरे समग्रं दीनं मां कार्यान्विते कर्ममोहाङ्गहीताङ्गं मामुद्धारं भवान्नवाय श्रीमद्भगवतास्यापि तथा पूजा प्रयत्नतः कर्तव्यं विधिनाकृत्य द्रौपदीकमण्डिताः ततः स्वश्रीफलं कृत्वा नमस्कारं समाचरेति स्तुतिं चित्तेन कर्तव्यं केवलं तदा श्रीमद्भगवताख्यावनोच्चेयोऽहं प्रत्यक्ष कृष्ण एव स्वीकृतोऽसि मया अनाथ मुख्यात्मभवसागरे मनोरथो द्वितीयोऽयं सफला सर्वथा त्वया विनिर्ध्येनैव कर्तव्यो दासोऽहं तव केशव एवं देवेन वचा प्रोक्ता वक्तारः चात्र पूजयेत् सम्भुस्याः सवस्त्रभूषादि पूजनान्ते तं च संस्तवेत् सुखरूपाः प्रमोद्यज्ञाः सर्वशास्त्रविशारदा एतत्कथा प्रकाशेन मद्ज्ञानं विनाशयाः तदग्रे नियमं पश्चात् कर्तव्या क्रियते तदा एतदेवं दीनवचा प्रोच्चा वक्तारं शास्त्रपूरे सम्पूज्या सम्भूतानि क्रियन्ते तं च संस्तते सुखारूपाः प्रमोदश्च सर्वशास्त्रविशारदा एतत्कथा प्रकाशेन मद्ज्ञानं विनाशयाः तदग्रे नियतां पाञ्चत् कर्तव्यं श्रेयसे मुदा सप्तरात्रं यथा सत्या धारणीया स एव हि वरुणं पाञ्चविप्राणां कथाहं भङ्गानिवृत्तये कर्तव्यं दैरजाभ्यां द्वादशाक्षरविद्यया दैवब्रह्माणान् वैष्णवं चान्यास्तथा कीर्तनकारिणा नत्वा सम्पूज्या तद्दाभ्या स्वयमासनमाविशेत् लोकवित्ताधनाङ्कारा पुत्रचिन्ता विवुत्तस्य च कथाचित्तं सुसम्मति स लभेत् फलम् उत्तमम् असूर्योदयसमारभ्याः साधत्या प्रहरकान्तिकं वाचिन्यं यथा सम्यक् धीरकण्ठं सुधीमताम् कथाविरामं कर्तव्यो मध्याह्नेह घटिकाव्येयं तत्कथामनुकार्यं वैकीर्तनं वैष्णवैस्तदा मलसूत्राजयार्थं हि मलवहारसुखावा हविष्यानेन कर्तव्यो ह्याकवारं कथार्थिनः उपोष्या सप्तरात्रं वै शक्तिक्षेत्रास्तृणु यस्पदाः
घृतपानं पयापानं कृत्वं वै शृणुयात् सुखम् फलाहारेण वभाव्यमेकं भुक्तेन वः पुनः सुखमासाद्य भवेद्यास्तु कर्तव्यं श्रवणाय च भोजनं तु परं मन्ये कथाश्रवणं कारणं नोपवासो वरं प्रोक्तं तथा कथाविघ्नं करो हरि घृतपानं पयापानं कृत्वा वै शृणुयात् सुखम् फलाहारेण वा भाव्यमेकभुक्तेन वा पुनः सुखसाध्यं भवेद्यात् कर्तव्यं श्रवणाय तथा भोजनं तु वरं मन्ये कथाश्रवणकारकं नोपवासो वरं प्रोक्तं कथाविघ्नं करो यदि सप्ताहावर्तिनां पुंसां नियमां शृणु नारदाः विष्णुदीक्षाविनीनानां नाधिकारं कथाश्रवेद ब्रह्मचार्यमधा सुप्तिकपत्रावल्यां च भोजनं कथा समाप्तो भुक्तिं च कुर्यात् नित्यं कथावृत्ति दवेदनं मधुतैलं च गरिष्ठात्रं तथैव च भावदुष्टा पर्युरुयीषां हियानिन्यं कथावृत्ति कामं क्रोधं मदं मानं मत्सरं लोभमेव च दम्भं मोहं तथा द्वेषां दुर्ये च कथामृति वेदवैष्णव विप्राणां गुरु गोवर्तिनां तथा स्त्रीराजमहतां निद्यां वर्जयेतं कथावृत्ति रजस्वलान्त्यजलं तेक्षा परिताभ्राच्यकैस्तथा द्वेषद्वीडावेदवश्च वेदवैष्णवविप्राणां गुरु गोवर्तिनां तथा स्त्रीराजमहतां नित्याः वर्जयेतं कथावृत्ति रजस्वालन्त्यां जम्बेलक्ष परितावर्तकेस्तथा द्विजद्विजण्डवेदावाह्यश्च न भवेद्यामावृते सत्यं च शोचं च दयां सोनमार्जनं विनयं तथा उदाहरणमासनं तद्वेदान् कुर्यात् कथावृत्तिं सत्यं शोचं दया सोनं मार्जनं विनयं तथा उदाहरणमानसं तदेवं कुर्यात् कथावृत्तिम् ददृक्ष्यश्च आरोग्ये निर्वाभ्या पापकर्मणान् अनप्यत्यो मोक्षकामा शृण्वायाश्च कथामिमाम् अपुष्पाः काकनवन्द्या बन्धवाया च मृतार्भक स्त्रवग्धगर्भाय च या रानीतया श्रव्या प्रयत्नताः एतेषु विधिना श्रावे तदाख्यातरं भवेत् अत्युक्तसमाः तथा दिव्यकोटियज्ञ फलप्रदा एवं कृत्वा प्रतिमुद्यामानमथोच्चरेत जन्माष्टमीं व्रतमिव कर्तव्यं फलकामिनीभिः अङ्किश्चरेण भक्तेषु प्रायो नोपज्य पावनग्रह श्रवणेनैव पूतनस्ते निष्पकाम वैष्णवो यता एवं नागाः यज्ञेऽस्मिन् समाप्ते स्त्रोत्रमिगेस्तदाः पुनस्तकस्य च भक्तुश्च पूजा कार्यादिभक्तिता प्रसादा तुलसीमालं श्रोत्रेभ्यश्च दीयतां मृदङ्गालालितां कर्तव्यं कीर्तनं तथा जयशब्दं नमःशब्दं शङ्खशब्दं च कारयेत् विप्रेभ्यो याश्चैकेभ्यश्च वित्तमन्त्रां च दीयतां विप्रक्तं चेत् भवेच्छोत्तं गीतं वाच्यं भरे हरि ग्रहतश्चेदम्भूमं कर्तव्यं कर्म शान्तये प्रतिश्लोकं तु जुह्याद्विधीनां दशमस्य च पायसां मधुसर्पीश्च ललिताश्च संयुतम् अथवा हवनं कुर्यान्यत्राश्च सुखसमाहिताः तन्मन्यात्वान्तपुण्या पुराणस्य परस्य च
त्वतः होमाशक्तो बुधो दुभ्यं दद्यातां फलकसिद्धे नानाशक्तिर्निरोधानां न्यूनताभिधिकान्नयोः दोषयोः प्राशमार्थं च पठेनाम सहस्त्रकं तेन स्यात् फलं सर्वं नासत्यास्मादधिकं करयत द्वादशं ब्राह्मणा होमशक्तो बुधौधौम्यं दद्याता फलसिद्धे नानशक्तान्द्रे निव दोषयो प्रासमार्थं च पठेनाम सहस्त्रकं तय्येन स्यात् सफलं सर्वं नास्यामदकधिकं यत द्वादशं ब्राह्मणाद् पश्चाद्वोजे तन्मन्धुपाये यशै दद्यात सुरवर्णां धेनुसा च व्रतभोज पूर्णत्वैतवे सप्तफलत्रयास्मितं स्वर्णमिदमिहं विधाय च तत्रास्य पुस्तकं स्यात्स्थानं लिखितं ललिताक्षरं सम्पूज्यावाहनाद्यैस्तद्रुपचार्यै स दक्षिणात् वस्त्रभूषणगन्धाद्यै पूजिताय यतात्मनेः आचार्यासुधीर्दत्त्वा मुक्तस्यादभवबन्धनैः एवं कृत्य विधानेन च विधानेन स्यादभवबन्धनैः फलतं स्यात् पुराणं तु श्रीमद्भगवतं शुभं धर्मकाममोक्षार्थं सततं स्यात् स्यान्निसंशयः कुमारौचुति ते कथितं सर्वं किं भूया श्रोतुमिच्छति श्रीमद्भगवतनैव श्रीमद्भगवद्गीताय इति ते कथितं सर्वं किं भूया श्रोतुमिच्छसि इति श्रीमद्भागवते नैव भुक्तिमुक्तिकरे श्रुतौ उवाच इति कृत्वातेन महात्मानं प्रोक्तो भगवते कथां सर्वपापहनं पुण्यं भुक्तिमुक्तिप्रदायिनीं शृण्वतां सर्वभूतानां सप्तां नियतात्मनां तदनेज्ञानवैराग्यं भक्तीनां भो पुष्टपरा तारुणं परमं चाभूताय पुष्टं परं तारुणे इत्युक्त्वा ते महाभागं प्रोक्षुर्भगवतीं कथां सर्वपापहरं पुण्यं भक्तिमुक्तिर्प्रदायिनीं शृण्वतां सर्वभूतानां सप्ताहं नियतात्मनं श्रियथा यदा विदिततो देवं दुष्टमं पुरुषोत्तमं ददन्ते ज्ञानवैराग्यं भक्तिना तरुणे परमं जातुर्सर्वभूता मनोहरं नारदाश्चार्भूतातो कृतार्थातो भूतसत्ते स्वयि मनोरथे पुलसीकृत्वा त्वसङ्गमं परमानन्दमभृताम् एवं कथां कर्मण्या नारदो भगवत्प्रियाः प्रेममार्गद्वदया वाचा तद्नुवाच कृताञ्जलि धन्योऽस्मान्नो गृह्यतोऽस्मीनां भवद्वीनां करुणापरैः अद्य मे भगवद्वालाञ्च सर्वपापहारो हरो हरि अश्रवणं सर्वधर्मेभ्यो वरं मन्ये तत् तपोधनः वैकुण्ठस्थो यथा कृत्वा श्रवणाद्या लभते श्रीसूतौवाच एवं द्रवति ते वै तत्र अद्य श्रवणं सर्वधर्मेभ्यो वरं मन्ये तपोधनं वैकुण्ठस्थो यथा कृष्णा श्रवणाद्यस्य लभ्यते श्रीसूत उवाच एवं ब्रुवन्ति वै तत्र नारदो वैष्णवोत्तमे परिगमनम् श्रवणं सर्वधर्मेभ्यो वरं धन्यो वरोदन वैकुण्ठस्थतो यथा कृष्णं श्रवणमाश्रय सुतोवाच एवं ब्रुवदेवैव तत्र नारदो वैष्णवोत्तमे परिभ्रमणः समायात शुक्रो योगेश्वरस्तदा
एवं ब्रुवति वै यत्र नारद वैष्णवोत्तमे वैज्ञा तत्रायतो षोडशारी वर्षिणं कस्त व्याससत्तमो ज्ञानं महाविद्वांसचन्द्रमा तत्राययो षोडशवर्षिकास्तदा व्यासात्ममो ज्ञानमहाब्धिचन्द्रमा कथावतासानि निजालवपूर्णा प्रेम्णा पठन् भागवतं शनैः शनैः दृष्टा सदस्या परमोरुते तेजसा सद्या समुस्तया मुत्या दुर्मर्हं समाना प्रत्यासुरस्विस्तमं पूजयाता स्थितोऽस्मि ननु मध्ये विद्यानां सुरसीनां समुचात् सामूतिरोवद संयुक्तं शृण्वतां महां कृतिम् श्रीशुकौवाच निगम्य कल्पाप्तरोर्गलितं फलं शुकामुखाब्दामृतद्रव्यसंयुत विपता भगवतीवत भगवतं रसमाल्यं मुरहो रसिका सुविभावुका धर्म प्रोक्ष्यन्त कैवल्यो धर्म प्रोक्ष्यन्त कैवद्वयोत्र परमो निर्मसत्वरायणं परासतां श्रीमद्भगवताते महानिकृते किं वा परो परेश्वरा श्रीमद्भगवतां पुराणं शीलान्ते यद्वेषाणां दुर्दना यज्ञा मेघबलं ज्ञानं परं क्रियते यत्र ज्ञानविरागं भक्तिसहितं येन